श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीवञ्जुलवल्ली वासुदेवमङ्गलं विस्मृत्यत्य विरजातीरं मणिमुक्ततटेरतिं दद्भ्यां भवतादभ्यां नित्यश्रीनित्यमङ्गलं रक्ताक्षचोलभूपस्य रक्षणे सततं रतिं ददद्यां देवताभ्यां स्यात् नित्यश्रीनित्यमङ्गलं शिलादतनयादीनां प्रभो प्रीतिं शिलामये ददद्भ्यां देवताभ्यां स्यात् नित्यश्रीनित्यमङ्गलं मेधाविमुनिचतस्तं चरणाम्बुजयोर्युगं ददद्भ्यां देवताभ्यां स्यात् नित्यश्रीनित्यमङ्गलं वरदानपटौ तस्मिन् शिलावौ प्रीतिमुद्भतां ददभ्यां देवताभ्यां स्यात् नित्यश्रीनित्यमङ्गलं वञ्जुलाम्बसमेताय वासुदेवाय दायिने वेनतेये परां शक्तिं नित्यश्रीनित्यमङ्गलं शङ्कर्षणमुखैः रूपैः पञ्चदा भवते पुरे सुगन्धगिरिनाम्नीः नित्यश्रीनित्यमङ्गलं प्रस्तरशीखगारुडपरिपूर्णरमापते मेधावितनयाकान्त तुभ्यं भवतु मङ्गलम् चापे चापि तथा मीने चरते वीतिकास्त्विह तुलाहीन खगेन्द्रेण तुभ्यं भवतु मङ्गलं श्रीमद्वञ्जुलवल्लीश शिलागरुडवाहन सुगन्धनगरीवास भूयात्ते भूरिमङ्गलं श्रियः कान्ताय कल्याणनिधियेर्तिनां सुगन्धगिरिवासाय श्रीनिवासाय मङ्गलम् इति श्रीवञ्जुलवल्ली वासुदेवमङ्गलं समाप्तम्।